श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्ययां न मे विदुः सुरगणाः प्रभवं नमर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। असम्मूढसमर्थेषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावः भयं चाभयमेव च। अहिंसा समता तुष्टिः तपोदानं यशो यशः। भवन्ति भावा भूतानां मत्त एव पृथग्विधाम्। महर्षय सप्त पूर्वे चत्वारो मनस्तथा मद्भावा मानसा जाता येषां लोक इमाः प्रजाः। एतां विभूतिं योगं च मम फर्स्ट டைம் சொல்லுங்க ஏதாம் ஃபர்ஸ்ட் டைம் சொல்லு एतां विभूतिं योगं च यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नाथ संशयः। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा मजन्ते मां बुधा भावसमन्विताः। चितामद्गता प्राणाः बोधयन्तः परस्परं कथयन्तः शवमानित्यं तुष्यन्ति च रमन्ति च। तेषां सद्गयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धिर्योगं तं येन माम उपयन्ति ते। येषामेवानुकम्पार्थम् अहमज्ञानजन्तमः नाशयामि आत्मभावस्तः ज्ञानदीपेन भास्वता। अर्जुनोवाच परं ब्रह्म परं धामं पवित्रं परब्रह्मवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम्। आहुस्त्वामिषयः सर्वे देवर्षिनारदास्तथा आसितो देवलो व्यासः भयं शैव ब्रवीष्यामि। सर्वमेतत्त्वं जितं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवः। अयमेवात्मनात्मानं तत्त्वं पुरुषोत्तम। भूतभावन भूतेश देवदेव जगत्पते। वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः। विभूतिर्बिर्लोकान् इमान् त्वं याप्य तिष्ठसि। विद्यामहं योगिन् त्वां सदा परिचिन्तयन्। केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। तदेनात्मनो योगं विभूतिं च जनार्दन। भूय कथय तृप्तिर्हि शण्वतो नास्ति मेऽमृतम्। श्रीभगवानुवाच अन्तते कथयिष्यामि
दिव्या ह्यात्मविभूतयः कालायत कुरुश्रेष्ठ नास्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूतशयस्थितः अहमादिश्य मध्यं च भूतानामन्त एव च